गणानान्ता गणपतिं हवामहे कविं कवीनामोपमश्रावस्तमं ज्येष्ठराजं ब्रह्माणां ब्रह्मणस्पत आनशृण्वन्नोतिभिस्सेदसादानम् ॐ श्री महागणपते नमः। श्रीगुरुभ्यो नमः। हरिः ओं। प्रहोता जातो महान्न बोविन्धश्रद्धा आसीददपाम्पस्थे तद्धिर्योदायिसते वयांसि यन्तावसो निविधते तानूपाः इमं विधन्तो अपां सधस्थे पशुन्नष्टं पदेर्नुक्मन् उवाच तन्तभुषिजो नमोऽभिरिच्छन्तो धीरा भृगावो विन्दन् इमं त्रुतो भूर्या विन्ददिच्छन् वै भुवसो मूर्धन्यज्ञायाः सचे वृद्धो जाता हरिमेषु नाभिर्युवा भवति रोचनस्य मन्द्रं होतारमुषिजो नमोऽभिप्राञ्चै यज्ञन् नेतारमध्वराणां विषामाकृन्वन्नरतिं पावकं हौव्यवाहं दधातो मानुषेषु प्रभुर्जयन्तं महां विपोधां मूरं पुरान्दर्माणं नयन्तो गर्भं वनान्दियन् दुर्हिरश्मशृण्णार्वानन्दनर्चं निपस्त्या सुत्रतस्ता भोजन् परिवीतो जोनो सीददन्तः अतः सङ्गृभ्या विषान्दमो नाविधर्मणा इन्द्रिरीयते नृण अस्या जरासोदमा मरित्रा अर्चद्धूमासो अग्नयः पावकाः श्वेते च यश्वात्रासो भुरण्यवो वनर्षदो वाजवो न सोमाः प्रजिह्वया भरते वेपो अग्निः प्रवयुना निचेतासा पृथिव्याः तमाजवश्रुतयन्तं पावकं मन्द्रं होतारन्दधिरे दृष्टं द्यावाजमग्निं पृथिवी जनिष्ठामापस्पष्टा भृगावो इंसुहोभिः ईळेण्यं प्रथमं मातरिष्वा देवास्तात् कर्मणा वेजत्रम् इन्पा देवादाधिरेहौ व्यवाहं पुरस्पृहो मानुषासो यजत्रं सयामन्नग्ने स्तुवते वयोधाः प्रदेवजन्यशसं हि पूर्वेः जगृप्माते दक्षिणमिन्द्रहस्तं वसूजवो वसुपते वसूनां विद्मा हित्वा गोपातिं शूरगुणां स्मभ्यञ्चित्रं प्रकाणं मृगिन्दाः स्वायुधं स्वासं सुनीथं चतुस्समुद्रं धनुनं चतुस्समुद्रं धरुणं मृगीणां चर्कृत्यं शंस्यं भूरिवारमस्मभ्यञ्चित्रं प्रकाणं मृगिन्दाः सुब्रह्मानन्देववन्तं बृहन्ता भृङ्गाभीरं पृथुबुद्धमिन्द्र श्रुतऋषिमुग्रमाभिमातिशाखामस्मभ्यञ्चित्रं प्रकाणं मृगिन्दाः सनद्वाजं विप्रावीरं तरुत्रं धनस्पृतं शोषवांसं सुदक्षं दस्युहनं पूर्भिदामिन्द्र सत्यमस्मभ्यञ्चित्रं प्रकाणं मृगिन्दाः अश्वावन्तं रथिनं विषाणं मृगिन्दाः अश्वावन्तं रथिनं वीरवन्तं सहस्रिणं शतिनं वाजामिन्द्र भद्रूरातं विप्रावीरं स्वर्गां स्मभ्यञ्चित्रं विषाणं मृगिन्दाः प्रसप्तगो मृतधीतिं सुमेधां बृहस्पतिं मतिरक्षा जिगाति य आङ्गिरसो नमासोपसद्योऽस्मभ्यञ्चित्रं विषाणं मृगिन्दाः वृषाणं मृगिन्दाः वणीवाणो मम दूता स इन्द्रं स्तोमाश्चरन्ति सुमतिरीयानाः हृदि स्पृको मनसा वच्यमाना स्मभ्यञ्चित्रं वृषाणं मृगिन्दाः हित्वा जामे दद्धितन्ना इन्द्रबृहन्तं क्षयमसानञ्जनानाम् अभितद्यावा पृथिवी गृह्णीतां स्मभ्यञ्चित्रं वृषाणं मृगिन्दाः अहं भुवं वसूनः पूर्व्यस्पतिरहं धनानि सञ्जायामि षष्वातः मां हावन्ते पितरन्न जन्तवो हन्दाशुषे विभाजामि भोजानम् अहमिन्द्रो रोधो वक्षो अथर्वणस्त्रता जगाजनयमहेर्धि अहं दस्युभ्यः परे नृम्नमादादे गोत्रासिख्यन् दधीचे मातरिष्वाणे मह्यन् दधीचे मातरिष्वाणे दधीचे मातरिष्वाणे मह्यन्त्वष्टा वज्रामतक्षदायि सम्मजी देवासो वृजन्नपकृतुं ममानीकं सूर्यस्यैव दुष्टरं मामार्यन्ति कृतेन कृत्वेन च अहमेतं गव्ययमश्व्यं पशुं पूरेषिणं साजाकेनाहिरण्ययं पुरोसहस्रांशीषामि दातुषे यन्मासो सुक्तिनो अमन्दिषोः अहमिन्द्रो न पराजिज्ञ इद्धननमृत्यवेवातस्थे कदाचन सोममिन् अहमिन्द्रो न पराजिज्ञ इद्धननमृत्यवेवातस्थे कदाचन
न मृत्युवेव तस्थे कदाचन सोममिन्मा सुन्वन्तो याचता वसुन मे पूरवस्सख्येरीशाथन अहमेताञ्छाश्वासतोद्वाद्वेन्द्रये वज्रैः युधये कृण्वत आह्वयामानाम् अवहन्मानाहनं दृढावदन्ननामस्युर्नमस्विनाः अभीदमेकमेको अस्मिन्निष्ठा लभीत्वा किमुत्रयः करन्ति खलेन परिशान् प्रतिहन्मि भूरि किं मा निन्दन्ति शत्रावो निन्द्राः अहं गुङ्गुभ्यो अथितिक्ममुष्कारवृषन्नवृत्रतुरं विक्षुधार्यं यत्परेण अहं गुङ्गुभ्यो अथितिक्ममुष्कारवृषन्नवृत्रतुरं मिषन्नवृत्रतुरं विक्षुधार्यं यत्पर्णिघ्नौतवा करञ्जहे प्राहं महे वृत्रहत्ये अशुश्रवे प्रमेणमी साप्य इषे भुजे भूद्गवामेषे सख्या कृण् तद्विता दिज्ञेदस्समिथेषु मह्यमादिदेनं शंस्यामुक्त्यङ्करं प्रनेमस्मिन् ददृशे सोमो अन्तर्गोपाने माविरस्था कृणोति स तिक्मशृङ्गं वृषभयुत्सन्द्रहस्तस्थो बहुले बद्धो अन्तः आदित्यानां वसूनां रुद्रियाणां देवो देवानां नमीनामि धाम ते मा भद्राय शवासे ततः कृणपराजितमस्त्र ते मा भद्राय शवासे ततः खुरपराजितमस्त्रतमशाल्हम् अहन्दां गृणते पूर्वं वस्वहं ब्रह्मा कृणवं मह्यं वृद्धानम् अहं भुवं यजामानस्य चोदिता यज्वनस्साक्षि विश्वस्मिन् भरे मान्धुरिन्द्रन्नामा देवता आदिवश्चक्मश्च पाञ्चाजन्तवाः अहं हरे वृषाणा विव्राता रघु अहं भद्रं शवासे धृत्नवादादे अहमत्कं कवये कृष्णथं मथैर्हङ्कुत्सामावमाभिरूतिभिः अहं शुष्णस्य स्नथि तावधर्यमं नयोरर आर्गिन्नामदस्यावे अहं पितेवावे तसूङ्ग्रभिट्टाये तुग्रङ्कुत्साजस्मति भञ्चरन्धयम् अहं भुवं यजामानस्य राजनिप्रयद्भरे तुजायेन प्रियाधृषे अहं रन्धयं मृगाजं चतुर्माणे इन्माजीहितवयुना चनानुषक अहं वेषन्नम्रमाजवेकरमहं सव्याजपट्रेभिमरन्धयम् अहं स यो न वावास्त्वं बृहद्राथं संवृत्रे वदासं वृत्रारूढम् अहं भुवं यजां यद्वर्धयन्तं प्रथयन्तमानुषग्दूरे पारे रजासो रोचनाकारम् अहं स यो न वावास्त्वं बृहद्राथं संवृत्रे वदासं वृत्रहारूढम् अहं यद्वर्धयन्तं प्रथयन्तमानुषग्दूरे पारे रजासो रोचनाकारम् अहं सूर्यस्य परियाम्याशु विप्रेतशेभिर्वहामान ओजासा इन्मा आसावो मनुष आहा निर्निजर्धकृषेदा संकृत्यं मथैः अहं सप्तहा नहुषो नहुष्टरः प्राश्रावजं शवासा तुर्वशं यदुम् अहन्या नाश्रावजं प्राश्रावजं शवासा तुर्वशं यदुम् अहन्या अन्यं सहासा सहस्करन्न बभ्राधातो नवतिञ्चावक्षयम् अहं सप्तस्रवतो धारियं वृषाद्रवित्व पृथिव्यां सीराधि अहमरणां सिवितीरामि सुक्रतुर्युधावीदं मनावे गातुमिष्टये अहं तदा सुधारयि यदा सुनदेवश्च न स्पष्टाधार्यद्दुषात् स्वार्हङ्गवामूधत्सु वक्षणा स्वामधोर्मधुष्वात्र्यं सोमामाशिरम् एवा देवां इन्द्रो विव्येन्द्रेण प्रच्योत्नेन मघवा सत्यराधाः विश्वेत्ता ते हरिवश्चीवो भितुरा स्वयशो गृह्णन्ति प्रभो महे मन्दमानाजान्धसोर्चा विश्वानाराज विश्वाभुवे इन्द्रस्य यस्य सुमाखं सहो महेश्रवो नुन्नञ्च रोदासि सपर्यताः असोचिन्नु सख्या नर्या इनस्तु तश्चर्कृत्य इन्द्रो मा वाते नरे विश्वा आसुधूर्कृवाजकृत्येषु सत्पते वृत्रे वाप्स्वा अभिसूरमन्दसे केते नरा इन्द्र एता इषे एते सुम्नं साधन्या अमियक्षान् केते वाजाया सूर्याजहिन्विरेके अप्सुत्वा सूर्वरा सुपुंस्ये भुवस्त्वमिन्द्र ब्रह्माणा महान् भुवो विश्वेषु सवानेषु यज्ञियाः भुवो नृंश्चोत् नो विश्वस्मिन् भरे ज्येष्ठश्च मन्त्रो विश्वचर्षणे अवानुकन्यायान्निज्ञमानसो महीन्त ओमात्रां कृष्टयो विदुः असोनुकामजरो वृद्धाश्च विश्वे देता समानातु तुमाक्रेशे एता विश्वा समानातु तुमाक्रेशे स्वयं सोनो सहसो जानी दधिषे वरा आजते पात्रं धर्मानेतना यज्ञो मन्त्रो ब्रह्मोद्यातं वचाः एते विप्रब्रह्मकृतश्रुते स च वसूनां च वसूनुश्च दावने
प्रते सुम्नस्य मनसा पथा भुवन्मदे सुतस्य सोम्यस्यान्धासः महत्तदुल्बं स्थवीरं तदा आसीद्येनाविष्टितः प्रविवेशीथापः विश्वा अपश्यद्बहुधा ते अग्ने जाता वेदस्तन्वो देव एकाः कोमा ददर्शकतमस्य देवो यो मे तन्वो बहुधा पर्यपश्यत् पाहामित्रावरुणा क्षियन्त्यग्नेर्विश्वास्समिधो देवयानीः ऐच्छामत्वा बहुधा जातवेदः प्रविष्टमग्ने अप्सोषाधीषु तन्त्वा आजमो आचिके चित्रभानो दशान्तरुष्यादातिरोचामानं होत्रादहं वारुणभ्यादाजन्ने देवमायुण जन्नत्रा देवाः तस्यामे तन्वो बहुधा निविष्टा एतमर्थन्नचिके ताहमग्निः ये हि मनुर्देवयुर्यज्ञकामोरङ्कृत्या तमाशिक्षेष्यग्ने सुगान् पथकृणिः देवयानान् वहाकप्यानि सुमनस्यमानः अग्ने पूर्वे भ्रातारो अर्थामेतं रथीवाग्दानमन्वावरीवोः तस्माद्भिया वारुणदूरमाजङ्गौरो न क्षेप्नो राविजेज्यायाः कुर्मस्त आयुर्जने यदग्ने यथा युक्तो जातवेदो नरिष्याः अथा वहासि सुमनस्यमानो भागं देवेभ्यो हविषत्सु जाता पर्याजान्मे अनुयाजांक्षके वाला नूर्जस्वन्तो हविषत्सन्तु भागम् अविशो दत्तभागं घृतं च प्रयाजान्मे अनुयाजांक्षके वाला नूर्जस्वन्तो हविषो नूर्जस्वन्तं हविषो दत्तभागं घृतं च तव प्रयाजान्मे अनुयाजांक्षके वाला नूर्जस्वन्तं हविषो दत्तभागं घृतं चापां पुरुषं चौषाधीनामग्नेश्च दीर्घमायुरस्तु देवाः तव प्रयाजा अनुयाजांक्षके वाला ऊर्जस्वन्तो हविषस्सन्तु भागाः तवाग्ने यज्ञो ओजमस्तु सर्वस्तुभ्यन्नमन्तां प्रदिशश्चतस्रः विश्वे देवाश्रास्तनामाजथेह होता आवृतो मनवय्यन्निषद्य प्रमे ब्रूतभागधेयं यथा भोजेन पथा हव्यमावो वहानि अहं होतान्यासीदं यजीयान् विश्वे देवा मरुतो माजुनन्ति अहारहरश्मिना धैर्यवं वां ब्रह्मा समिद्धावति साहोतिर्वाम् अजंयो होता किरुसयमस्य कमप्योहे इत्सामञ्जन्ति देवाः अहारहर्जायते मासि मास्यथा देवादाधिरे हव्यवाहं मान् देवादाधिरे हव्यवाहमपल्लुक्तं बहुकृत्राचनन्तम् अग्निर्विद्वान् यज्ञन्नः कल्पयाति पञ्चाजामन्त्रवृतं सप्ततन्तुम् आवो यक्षमृतत्वं सुवीर्यं यथा आवो देवावरीवक्राणि आबाक्वोर्भद्रमिन्द्रस्य धेयामथेमा विश्वाः प्रदानाजयाति त्रीणि शतात्रे सहस्रान्यत्निं त्रिंशच्च देवा नवाचा सपर्यन्न औक्षं घृतेरस्त्रेणन् बर्हिरस्मा आदिद्धोतारण्या साधयन्त यमेच्छा ममनासासो ओयमागाद्यज्ञस्या विद्वान् परोषचिकित्वान् स नो जिक्यद्देवता आता यजीयान्निषत्सन्तारः पूर्वो अस्मत् अराधिहोता आनिषदा यजीयानभिप्रियांसि सुधीता निहिक्षत यजामहै यज्ञियान् हन्ता देवान् ईळामः ईड्यां आज्येन सा भीमाकरदेवहोतिन्नो देववीतिन्नो अद्य यज्ञस्याजित्वा मा विदामगुह्यां स आजुरागात् स्वरभिर्वसानो भद्रामाकरदेवहोतिन्नो अद्य तदद्य वाचः प्रथमं मासीय एणासूरां अभिदेवासाम ऊर्जाद उतयज्ञियासः पञ्चाजनाममाहोत्रञ्जोषद्धं पञ्चजनाममाहोत्रञ्जोषन्तां गोजाता उतये यज्ञियासः पृथिवीनः पार्थिवात्तात् त्वं हासोऽन्तरिक्षं दिव्यात्तात् तस्मान् तन्तुं तन्मन्रजासो भानुमन्वेः ज्योतिष्मथः पतो रक्षधिया कृतान् अनुल्बनं वाजतजोगु वामपो मनुर्भवजनया देव्यञ्जनम् अक्षाणहो नक्यतनोत सौम्या इष्टोणद्धं रक्षणा ओतविंशता अष्टावन्धुरं वहताभितोऽर्थयेन देवासो अनाजन्नभिप्रियम् अश्मन्वतीरीयते सम्भ्राभद्वमुत्तिष्ठत प्रतारता सखायः अत्राजहामये असन्नशेवा शिवान् वजमुत्तारे माभिवाजान् त्वष्टा माजावेदपसामपस्तामो बिभ्रतात्रा देवपानानि सन्तामा शिशीते नूनं पार्श्वं स्वास्येन वृक्षा देताशो ब्रह्मानस्पतिः सतो नूनं कावयस्संसीषितवाचीभिर्याभिरमृता आजतकथा विद्वांसपदागुक्यानि कर्तन एना देवासो अमृतत्वमानुषुः गर्भे जोषामदाधुर्वत्समासन्यापीच्येन मनासोत जिह्वया स विश्वाः सुमना योग्या अभिषेषा स
निर्वनते कारयिज्जितिं तां सुते कीर्तिं माघवन्महित्वा इत्ताबीते तां सुते कीर्तिं माघवन्महित्वा इत्ताबीते अक्वाजेतां वजोत् योद्भीते रोदासी अक्वाजेतां प्रावो देवां आति रोदा समोज प्रजाजयित्वस्य इदसिखेन्द्र इदचारस्तन्वा वावर्धानो बलानीन्द्र प्रभ्रुवानो जनेषु माजेत्सा तेजानि युद्धान्याहुरणाद्य शत्रुन्ननुपुरा विवित्से कौनुते महिमनः समस्यास्मत्पूर्वर्षयोऽन्तमापुः यन्मातरञ्च पितरञ्च साकमजानेथास्तन्वा अस्वाजाः चत्वारि ते असुर्याणि नामादाभ्यानि महिषस्या सन्ति त्वमङ्गतानि विश्वानि वित्सेभिः कर्माणि मघवञ्च कर्ता त्वं विश्वादधिषे केवलानि यान्याविर्या च गुहावसोनि काममिन्मे मघवन्मावितारि त्वमाज्ञाता त्वमिन्द्रासि दाता यो दधात् ज्योतिषि ज्योतिरन्तर्योऽस्य जन्मधूना संवधूनि अध प्रियं शोषमिन्द्राय मन्म ब्रह्मकृतो बृहदुक्तादवाचि दूरे तन्नाम गुह्यं पराचैरित्वा भीते अक्वाजेतां वजोधै उदस्तब्धा पृथिवीन्द्यां भीके भ्रातुः पुत्रान् माघवन् पृथ्वीजानः महत्तन्नाम गुह्यं पुरस्पृकेण भूतं जनयो येन भव्यं प्रत्नं जातं ज्योतिर्यदस्य प्रियं प्रिया समाविशन्त पञ्च आरोदासि अप्रणादोत मध्यं पञ्च देवाङ्ग्रेतुष सप्त सप्त यदुष औच्च प्रथमामभान् यदुष औच्च प्रथमाभानामजानयो एना पुष्टस्य पुष्टं यत्ते जामित्वमवारं परस्यामहन्मा हत्या आसुरत्वमेकं विधुन्दद्राणं समाने बहूना युवान् स देवाङ्ग्रेतुष सप्त सप्त चतुष्त्रिंशता पुरुधा विचट्टे स्वरूपेण ज्योतिषा विव्रातेन यदुष औच्च प्रथमाभानामजानयो एना पुष्टस्य पुष्टं यत्ते जामित्वमवारं परस्यामहन्मा हत्या आसुरत्वमेकं विधुन्दद्राणं समाने बहूना युवानं सन्तं फलितो जागार देवस्य पक्षिकाव्यं महित्वाद्याममारसख्य समाना शाक्माना शाको आरुणस्सु पर्ण आयो महर्षोरस्सना दनीलः यच्चिकेता सत्यमित्तन्नमोघं वसुस्पार्हमुतजेतो तदाता ऐभिर्ददेवज्ञापोंस्यान् येभिरौक्यद्वृत्तहत्याय वद्रे ये कर्माणः क्रियमाणस्य मह्नरे ते कर्ममुतजाजिन्त देवाः युजा कर्माणि जनयन् विश्वोजाश्वस्तिः विश्वमानास्तु राशात् पीत्वी सोमस्य दिव आवृधानशूरो निर्युदादा मध्यस्योन इदन्त एकं पर ओत एकं तृतीयेण ज्योतिषा संवेशस्व संवेशाने तन्वा अश्चारूरेधिप्रियो देवानां परमे जनित्रे तनूष्टे वाजिन्तन्वा अन्नयन्ति वाममस्मभ्यं धातुटर्मतुभ्यम् अक्रेतो महोधरुणाज देवान् दिवि ज्योतिस्ममामिमीयाः वाज्यासि वाजिनेना सुवेणे सोवितस्तोमं सुवितो दिवङ्गाः सुवितो धर्मप्रथमानो सत्यासु वितो देवान् सुवितो नुपत्मा महिम्न एषां पितरश्च नेषीरे देवा देवेष्वा दधुरपिकर्तुं समाविव्यचुरतयान्यत्पीठरेषां तनोषणवेवशुः पुनः पुनः सहोभिर्विश्वं परिचक्रमोर्जपूर्वाधामान्यमेतामिमानाः तनोष विश्वा भुवानानि ये मिरे प्रासारेन्तपुरध प्रजानो त्रिधासु नवो सूरं स्वर्विदमास्थापयन्त श्रियेण कर्माणा स्वां प्रजां पितरः पित्र्यं सह आवारेष्वदधुस्तन्तु माता तं नावानक्रोधपदिश पृथिव्या स्वस्तिभिरति दुर्गानि विश्वा स्वां प्रजां बृहदुक्थो महित्वा वारेष्वदधादा परेषु मा प्रगामपथो वयं मा जिज्ञादिन्द्रसोमिनाः मान्तस्थुर्नो अरातयः यो यज्ञस्य प्रसादानस्तन्तुर्देवेष्वातातः तमाहूतन्नशेमहे मनोन्वाहुवामहे नाराशंसेन सोमेन पितॄणां च मन्नाभे आताजेतु मनः पुनः कृत्वे दक्षाज जीवसे जोक्षसूर्यन्द्रिके पुनरेणः पितरो मनो ददातु दैव्यो जनाः जीवं व्रातं सचेमहे वयं सोमव्रते तव मनस्तनोटि बिभ्रातः प्रजावन्तः सचेमहे यत्ते यमं वै वस्वतं मनो जगामादूरकं तत्त आवर्तयामसि हक्षयाज जीवसे यत्ते दिवं यत्पृथिवीं मनो जगामादूरकं तत्त आवर्तयामसि हक्षयाज जीवसे यत्ते भूमिं चतुर्भिट्टिं मनो जगामादूरकं तत्त आवर्तयामसि हक्षयाज जीवसे यत्ते चतुस्रप्रदिशो मनो जगामादूरकं तत्त आवर्तयामसि हक्षयाज जीवसे यत्ते समुद्रमण्डलं मनो जगामादूरकं तत्त आवर्तयामसि हक्षयाज जीवसे यत्ते मरीचि प्रभतो मनो जगामादूरकं तत्त आवर्तयामसि हक्षयाज जीवसे
यत्ते अपो इदोषधीर्मणो जगामादूरकं तत् आवर्तयामसि क्षयाय जीवसे यत्ते सूर्यं यदुषसम्मणो जगामादूरकं तत् आवर्तयामसि क्षयाय जीवसे यत्ते पर्वतान् बृहतो मनो जगामादूरकं तत् आवर्तयामसि क्षयाय जीवसे यत्ते विश्वामिदं जगन्मनो जगामादूरकं तत् आवर्तयामसि क्षयाय जीवसे यत्ते पराः परावतो मनो जगामादूरकं तत् आवर्तयामसि क्षयाय जीवसे यत्ते भूतं च भव्यं च मनो जगामादूरकं तत् आवर्तयामसि क्षयाय जीवसे प्रतार्याजुः प्रतर्नवी यस्तातारेव कृतोमता रथस्य अधच्यवान् उत्तावीत्यर्थं परातरं सुनिर्तर्जिहितां सा मण्डुराजे निधिमन्मन्नं करामहे सुपूर्धश्रवांसि तानो विश्वानि जरितामामत्तु परातरं सुनिर्तर्जिहिताम् अभीष्वा अर्यः पोंस्यैर्भवे मध्योर्न भूमिं गिरयो नाद्रान् तानो विश्वानि जरिता चीकेत परातरं सुनिर्तर्जिहितां मोषण सोमवृत्यवे परादाः पश्ये मनुसूर्य मुच्चरन्तं विभिर्हितं जारिमासूनोऽस्तु परातरं सुनिर्तर्जिहिताम् असूनीते मनो अस्मासु धारय जीवातावे सुप्रतीरान् आजोः तारन्धिनः सूर्यस्य सन्दृशे घृतेन त्वं तन्वं वर्धयस्व असूनीते पुनरस्मासु चक्षुः पुनः प्राणमिहनो देहि भोगं ज्योक्पश्येम सूर्यामुच्चरन्तमनोमते मलयान् स्वस्ति पुनरेण असुं पृथिवी ददातु पुनर्द्योर्देवी पुनरन्तरिक्षं पुनरेण सोमस्तन्नं ददातु पुनः पूषापथ्या आया स्वस्तिः शम्रोदासी सुमन्धावे चिक्वीर्तस्या मातरा भरातामपयद्रपोद्यो पृथिविक्रमारपो मूर्ते किञ्चनामामते अवद्वके अवत्रिका दिवश्चारन्ति भेषजा क्षमाचार्त्निवे एकं भरातामपयद्रपोद्यो पृथिविक्रमारपो मूर्ते किञ्चनामामते समिन्द्रेरयगामानत्वाहय्य आवागदुषीनरान्यानाः भरातामपयद्रपोद्यो पृथिविक्रमारपो मूर्ते किञ्चनामामते आजनन्देषु सन्दृशं माहीनानां वस्तुतम् अगन्मभिभ्रातो नमः असावातिनितोषाणं द्वेषन्नीजयिनं रथं भजेराथस्य तत्पातिं योजनान्मैषाङ्गीवाति तस्थोपवीरवान् उतापावीरवान् उदा यस्येक्ष्वाकुरुपव्रतेरेवान् माराये दाते दिवीव पञ्चाकृष्टयाः इन्द्रक्षत्रासामातिषु रथप्रोष्ठेषु धार्या दिवीव सूर्यन्द्रिके अगस्तस्य नभ्यसप्तीजुनक्षिरोहिता पणेन्यक्रमेरभिविश्वान् राजन्नराधसाः अजं माताजं पिताजं जीवातुरागामत इदं तव प्रसर्पानं सुबन्धवे निरीः यथा जुगम्बार्त्रयानक्यन्ति धरुणाजकम् एवादाधारते मनो जीवातावेन मृत्यवेतो अरिष्टतातये यथेयं पृथिवी महीदाधारेवान् वनस्पतीन् एवादाधारते मनो जीवातावेन मृत्यवेतो अरिष्टतातये इमादहं वै वस्वता सुबन्धोर्मनाभारं जीवातावेन मृत्यवेतो अरिष्टतातये ज्ञा अक्वातो वावातिन्यक्तपति सूर्याः नीचीनामज्ञादूहेन्यक् भवतु तेरपाः अजं मे हस्तो भगावान् यं मे भगावत्तरः अजं मे शुभेषु जोजं शुभाभिमृषणः इदमित्सारोद्रं गूर्तवाचा ब्रह्मकृत्वा सत्यामन्तराजौ प्राणायदस्य पितरा मह्मनेष्ठाः परशक्तिस्थे अहन्ना सप्तहोत्रेण सैद्धानाजदभ्याजमन्वञ्च्यवान् सुदैः रममीतवेदिं तूर्वाजानो गूर्तवाचस्तमः क्रोधो नरेता इतवोति सिञ्चत मनोनयेषु हवानेषु दिक्मं विपश्यत्यावनुतोद्रवन्ता आयश्वर्याभिस्तुविन्नस्या श्रीनीतादिशङ्गभस्तौ कृष्णाजित् गोष्वार्णेषु तीदद्दिवो न पाताश्विनाह्वेवां वीतं मे यज्ञमागातं मे अन्नं वन्वां सानेषमस्पृतद्रु प्रतिष्ठयस्या वीरकर्म विष्णुधनुष्ठितन्नुनर्योपौहत पुनस्तदा व्रेह यत्कनाजादु हितुरानुभृतमनर्वा मध्यायत्कर्त्वमभावदभिके कामं गृह्णाने पितरी युवत्यां मनानक्रेतो जहतुर्वियन्तासानोन्शिक्तं सुकृतस्य योनौ पिताजत्स्वां दुहितरामधिष्कन् मया रेतस्सञ्जक्मानोर्चिञ्चत स्वाद्योजनयन् ब्रह्मादेवा वास्तोत्पतिं प्रतपान् निरातिक्षन् स ईम्रकाणफेणामस्य दाजोस्मदापरेतपाभ्रजेताः सरत्पदान दक्षिणा परावग्नतान मे प्रकन्यो जगृभ्रे मक्कोणवन्य प्रजाया उपब्धिरग्निन्नोपासीत दूधाः सनीते ध्वं सनीतो तवाजं सधर्ता जज्ञे सहासाजवीयुत मक्षोकनाया अस्य कन्नवक्वार्तं वदन्तर्चेत्यमग्नन् विबर्हासो ज उपागोपमागोर्दक्षिणासो अच्युतादुदुःखन् मक्षोकनाया अस्य कन्नवीयो राधो नरेतार्थमित्तोरन्यन् शुचियत्ते रेक्न आजाजन्ततवर्धुगाया पया स्त्रियाजाः पश्वाजत् पश्चाव्यूता बुधन्ते दिब्रवेति वक्तरेररानः वसोर्वसुत्वाकारवो नेहा विश्वं विवेष्टि द्रवेणमुपक्षो
तदिन्दस्य परिषत्मानो अक्मन् पुरोसदन्तो नार्कदं बिभित्सन् विशुष्णस्य सङ्ग्राथितमनर्वा विदत्पूर्वप्रजातस्य गुहाजित भर्गो हनामोत यस्या देवा स्वा अर्णये त्रिषधत्ते निषेदुः अग्निर्हनामोत जातवेदातुदिनो होतर्तस्य होता धृक सत्यामेरौद्रावृच्चिमन्ताना सत्या इन्द्रगोर्तये जग्धे मनुष्वृत्तपरिचेररानामन्दोहितप्रायसा विक्षियज्यो अयं स्तुतो राजा वन्दिवेधा पश्च विप्रस्तरति स्वसेतुः स कक्षीवन्तं रेजयत्सो अग्निन्नेमिन्नचक्रमर्वातो रघुद्रो सत्पिबन्धुर्वैतरिणो इष्टासवर्धुन्देनुमट्वं दुःखद्धैः संयन्मित्रावरो नावृञ्ज उक्थैर्ज्येष्ठेभिरर्यमनं वरूथैः तद्बन्धु सूर्यर्दिविते दीन्धाना भाने दिष्टोरपतिप्रवेणन् सा नो नाभिपरमास्य वा आगाहं तत्पश्चाकातिदश्चिदासा यम्मेणाभिर्हमे सदस्तामि मे देवा अजमस्मि सर्वाः द्विजाः प्रथमजार्तस्येहं धेनुराधुहज्जाजामाना अधातु मन्द्रो आर्तिर्विभावावस्यते विवर्तन निर्वाणेषात् ऊर्ध्वायत्रे निर्नशिषुर् ऊर्ध्वायत्रे निर्नशिषुर्धन्मक्षो स्थिरं चे वृद्धं सूतमाता अधागाव उपामातिङ्कनाया अनुष्वान्तस्य कस्याचित् परेजुः धत्वं सुद्रविणो नस्तय्यालाट् प्रघ्नस्य वा वृद्धे सोनुताभे अधत्वमिन्द्रविद्यास्मान् महो राजेन्द्रपते वज्रबाहुः रक्षा च नो मघोणपाय सूरीना नेहसस्ते अरिवो भिट्टो अदेद्राजानागभिट्टो सरत्सरण्युकारवेदन्योः विप्रप्रेष्ठस्य केषां बभूव परा च वक्षादुतपर्कदेनान् अदान्वस्य जैन्यस्य पुष्टो वृथारे भन्त इमहे तदोनो सरण्युरस्य सोनुरश्व विप्रश्चाचित्रवाच्च सातु सरण्युरस्य सोनुरश्व विप्रश्चाचित्रवाच्च सातु योर्यदि सख्याया स्वे श्रद्धास्तोमं जुरुषे नमस्मान् विश्वत्रे नमस्मान् विश्वत्रयस्मिन्नागिरसमीचे पूर्वी वा गातुर्दाशत् सोनृतायै सगृणानो अद्भिर्देववानिति सुमन्धुर्नमासा सूक्तैः वर्धादुक्थैर्वचोभिराहिणो नं व्यधैतपयास स्त्रियायाः त ऊषणो महोयाजन्ता भूतदेवास ऊतये सजोषाः त ऊषणो महोयाजत्रा भूतदेवास ऊतये सजोषाः एवाजां अनायता वियन्तो ये स्थानि चेतारो अमूराः ए यज्ञेन दक्षिणया समक्ताः हरिः ओम्।